कल्याणवृष्टिभिरवामृतपूरिताभिर्लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भक्तिमतां जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दने सुसलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायतसोदरस्य त्वद्विग्रहस्य सुधया परया प्लुतस्य ईशे त्वभावकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतियुगं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पभावसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेषु ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपूर्यमाणः क्रूरः कथं नु भविता गरलस्य वेगः आश्वासनाय किल मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहयोः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च वसुधां महतीं ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि दत्तदृष्टिम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा वचसा स्मरामि त्वामेव नौमि शरणं जगति त्वमेव लक्ष्येषु सत्स्वपि तवाक्षिविलोकनाना मालोकय त्रिपुरसुन्दरि मां कथञ्चित् नूनं मायापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते च ह्रीं ह्रीमिति प्रतिदिनं जपतां जनानां किं नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीयां स्तान् सेवते मधुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि
साम्राज्यदानकुशलानि सरोरुहाक्षि त्वद्वन्दनानि दुरितौघहरोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहरणकल्पितताण्डवस्य देवस्य खण्डपरशुः परमेश्वरस्य पाशाङ्कुशैकछवसरासनपुष्पवाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कषोडम् भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणमुदितं परमामृतार्द्रम् ह्रीङ्कारमेव तव धाम तदेव रूपं त्वन्नाम सुन्दरि सरोजनिवासमूले त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसंभवादे ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं पुत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवेत् तस्य क्षोणिभुजो भवन्ति वसगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः कल्याणवृष्टिभिरवामृतपूरिताभिर्लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भक्तिमतां जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दने सुसलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायतसोदरस्य त्वद्विग्रहस्य सुधया परया प्लुतस्य ईशे त्वभावकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतियुगं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पभावसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेषु ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपूर्यमाणः क्रूरः कथं नु भविता गरलस्य वेगः आश्वासनाय किल मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य
सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहुयुः प्रणामः। किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च वसुधां महतीं ददाति। कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं। त्वय्येव भक्तिभरितं त्वयि दत्तदृष्टिम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु। त्वामेव देवि मनसा वचसा स्मरामि त्वामेव नौमि शरणं जगति त्वमेव। लक्ष्येषु सत्स्वपि तवाक्षिविलोकनाना मालोकय त्रिपुरसुन्दरि मां कथञ्चित्। नूनं मायापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते च। ह्रीं ह्रीमिति प्रतिदिनं जपतां जनानां किं नाम दुर्लभमिह त्रिपुराधिवासे। मालाकिरीटमदवारणमाननीयां स्तां सेवते मधुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानकुशलानि सरोरुहाक्षि। त्वद्वन्दनानि दुरितौघहरोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम्। कल्पोपसंहरणकल्पितताण्डवस्य देवस्य खण्डपरशुः परमेश्वरस्य पाशाङ्कुशैकछवसरासनपुष्पवाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कषोणम्। भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणमुदितं परमामृतार्द्रम्। ह्रीङ्कारमेव तव धाम तदेव रूपं त्वन्नाम सुन्दरि सरोजनिवासमूले। त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसंभवादेः। ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं पुत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवेत्। तस्य क्षोणिभुजो भवन्ति वसगा लक्ष्मीश्चिरस्थायिनी। वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः। कल्याणवृष्टिभिरवामृतपूरिताभिर्लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः। सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भक्तिमतां जनानाम्।
एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दने सुसलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायतसोदरस्य त्वद्विग्रहस्य सुधया परया प्लुतस्य ईशे त्वभावकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतियुगं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्स्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पभावसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेषु ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपूर्यमाणः क्रूरः कथं नु भविता गरलस्य वेगः आश्वासनाय किल मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहुयुः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च वसुधां महतीं ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि दत्तदृष्टिम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा वचसा स्मरामि त्वामेव नौमि शरणं जगति त्वमेव लक्ष्येषु सत्स्वपि तवाक्षिविलोकनाना मालोकय त्रिपुरसुन्दरि मां कथञ्चित् नूनं मायापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते च ह्रीं ह्रीमिति प्रतिदिनं जपतां जनानां किं नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीयां स्तान् सेवते मधुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानकुशलानि सरोरुहाक्षि त्वद्वन्दनानि दुरितौघहरोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहरणकल्पितताण्डवस्य
देवस्य खण्डपरशुः परमेश्वरस्य पाशाङ्कुशैकछवसरासनपुष्पवाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धम् तेजः परं बहुलकुङ्कुमपङ्कषोणम् भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणमुदितं परमामृतार्द्रम् ह्रीङ्कारमेव तव धाम तदेव रूपम् त्वन्नाम सुन्दरि सरोजनिवासमूले त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितम् पुत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवेत् तस्य क्षोणिभुजो भवन्ति वसगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः कल्याणवृष्टिभिरवामृतपूरिताभिर्लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भक्तिमतां जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दने सुसलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायतसोदरस्य त्वद्विग्रहस्य सुधया परया प्लुतस्य ईशे त्वभावकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतियुगं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पभावसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेषु ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपूर्यमाणः क्रूरः कथं नु भविता गरलस्य वेगः आश्वासनाय किल मातरिदं तवार्धम् देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहयोः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रम् द्वे चामरे च वसुधां महतीं ददाति
कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथम् त्वय्येव भक्तिभरितं त्वयि दत्तदृष्टिम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा वचसा स्मरामि त्वामेव नौमि शरणं जगति त्वमेव लक्ष्येषु सत्स्वपि तवाक्षिविलोकनाना मालोकय त्रिपुरसुन्दरि मां कथञ्चित् नूनं मायापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते च ह्रीं ह्रीमिति प्रतिदिनं जपतां जनानां किं नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीयां स्तान् सेवते मधुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानकुशलानि सरोरुहाक्षि त्वद्वन्दनानि दुरितौघहरोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहरणकल्पितताण्डवस्य देवस्य खण्डपरशुः परमेश्वरस्य पाशाङ्कुशैकछवसरासनपुष्पवाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धम् तेजः परं बहुलकुङ्कुमपङ्कषोडम् भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणमुदितं परमामृतार्द्रम् ह्रीङ्कारमेव तव धाम तदेव रूपम् त्वन्नाम सुन्दरि सरोजनिवासमूले त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितम् पुत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवेत् तस्य क्षोणिभुजो भवन्ति वसगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः कल्याणवृष्टिभिरवामृतपूरिताभिर्लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भक्तिमतां जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायतसोदरस्य त्वद्विग्रहस्य सुधया परया प्लुतस्य
ईशे त्वभावकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतियुगं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्स्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पभावसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेषु ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपूर्यमाणः क्रूरः कथं नु भविता गरलस्य वेगः आश्वासनाय किल मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहुयुः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च वसुधां महतीं ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि दत्तदृष्टिम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा वचसा स्मरामि त्वामेव नौमि शरणं जगति त्वमेव लक्ष्येषु सत्स्वपि तवाक्षिविलोकनाना मालोकय त्रिपुरसुन्दरि मां कथञ्चित् नूनं मायापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते च ह्रीं ह्रीमिति प्रतिदिनं जपतां जनानां किं नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीयां स्तां सेवते मधुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानकुशलानि सरोरुहाक्षि त्वद्वन्दनानि दुरितौघहरोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहरणकल्पितताण्डवस्य देवस्य खण्डपरशुः परमेश्वरस्य पाशाङ्कुशैकछवशरासनपुष्पवाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कशोणम्
भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणमुदितं परमामृतार्द्रम् ह्रीङ्कारमेव तव धाम तदेव रूपं त्वन्नाम सुन्दरि सरोजनिवासमूले त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसंभवादे ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं पुत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवेत् तस्य क्षोणिभुजो भवन्ति वसगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः कल्याणवृष्टिभिरवामृतपूरिताभिर्लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भक्तिमतां जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दने सुसलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायतसोदरस्य त्वद्विग्रहस्य सुधया परया प्लुतस्य ईशे त्वभावकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतियुगं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पभावसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेषु ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपूर्यमाणः क्रूरः कथं नु भविता गरलस्य वेगः आश्वासनाय किल मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहयोः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च वसुधां महतीं ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि दत्तदृष्टिम् हन्तेतरेष्वपि मनांसि निधाय चान्ये
भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा वचसा स्मरामि त्वामेव नौमि शरणं जगति त्वमेव लक्ष्येषु सत्स्वपि तवाक्षि विलोकनाना मालोकय त्रिपुरसुन्दरि मां कथञ्चित् नूनं मायापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते च ह्रीं ह्रीमिति प्रतिदिनं जपतां जनानां किं नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीयां स्तान् सेवते मधुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानकुशलानि सरोरुहाक्षि त्वद्वन्दनानि दुरितौघहरोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहरणकल्पितताण्डवस्य देवस्य खण्डपरशुः परमेश्वरस्य पाशाङ्कुशैकछवसरासनपुष्पवाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कषोडम् भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणमुदितं परमामृतार्द्रम् ह्रीङ्कारमेव तव धाम तदेव रूपं त्वन्नाम सुन्दरि सरोजनिवासमूले त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसंभवादे ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं पुत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवेत् तस्य क्षोणिभुजो भवन्ति वसगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः कल्याणवृष्टिभिरवामृतपूरिताभिर्लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भक्तिमतां जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दने सुसलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायतसोदरस्य त्वद्विग्रहस्य सुधया परया प्लुतस्य ईशे त्वभावकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतियुगं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत् प्रणतिं करोति
लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पभावसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेषु ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपूर्यमाणः क्रूरः कथं नु भविता गरलस्य वेगः आश्वासनाय किल मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहुयुः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च वसुधां महतीं ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि दत्तदृष्टिं हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा वचसा स्मरामि त्वामेव नौमि शरणं जगति त्वमेव लक्ष्येषु सत्स्वपि तवाक्षिविलोकनाना मालोकय त्रिपुरसुन्दरि मां कथञ्चित् नूनं मायापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते च ह्रीं ह्रीमिति प्रतिदिनं जपतां जनानां किं नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीयां स्तां सेवते मधुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानकुशलानि सरोरुहाक्षि त्वद्वन्दनानि दुरितौघहरोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहरणकल्पितताण्डवस्य देवस्य खण्डपरशुः परमेश्वरस्य पाशाङ्कुशैकछवसरासनपुष्पवाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कषोणम् भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणमुदितं परमामृतार्द्रम् ह्रीङ्कारमेव तव धाम तदेव रूपं त्वन्नाम सुन्दरि सरोजनिवासमूले
त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसंभवादेः ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं पुत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवेत् तस्य क्षोणिभुजो भवन्ति वसगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः।